पुरुषः पादोऽस्य भवत्पुनाः ततो विश्वं विक्रामत्साशनानशने अभि तस्माद्विराडो जायत विराजो अधिपुरुषः स जातोऽत्यरिच्यतपश्चाद्भूमिमथो पुनः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मशरद्भिः तयज्ञं बलिः शुक्रोक्षं पुरुषं जातमग्रतः तेन देवा यजन्त साध्यार्हयष्टये तस्माद्यज्ञात् सर्वभूतः सम्भूतं पृषदाच्च पशून्तांशकरे वायव्यान्ग्राम्याष्टये तस्माद्यज्ञात् सर्वभूतरुजः सामानि जग्निरे छन्दांसि जग्निरे तस्मादजायत तस्मादश्वा अजायन्त एकेषो भयाततः गावो अजग्निरे तस्माज्जाता अजावयाः यत्पुरुषं व्यदातु प्रतिधा व्यकल्पयन् मुखं जिमस्य गौ बाहू काऊरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुरा